ओंकार बिन्दुसंजगतं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैव ओंकाराय नमो नमः। निरन्तिरुषयो देवा नमस्त स्वरूपो सागुणा नरा नमन्ति देवतां नकराय नमो नमः। महादेवो महात्मन मुख्योद्यानं परायणं परायणं महापापं हरं देवो मकराय नमो नमः। शिवो शान्तो जगन्नाथो लोकानुग्रहकारकं शिवोमेकपदं नित्यं शिखराय नमो नमः। वाहनं वृषभोजस्य वासुकी कण्ठभूषणं वामशक्तिधरं देव वाकराय नमो नमः। यत्र यत्र स्थितं देव सर्वव्यापी महेश्वर जय गुरु सर्वदेवानां योगराय नमो नमः। षडाक्षरं इदंस्तत्र जपठेत् शिव समीपे शिव लोकमवाप्नोति शिवे बहस मदमददे। इति श्री रुद्रजामले उमामहेश्वर संवादे शिव षडाक्षर स्तोत्र सम्पन्नं।